इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अबुधाब्याः राजकुमारः, संयुक्तारबामीरात सशस्त्रबलस्य उपप्रमुखः कमाण्डर शेख मोहम्मद बिन जायेद अल नहयानः च अद्य एकस्मिन् प्रातिभासिके शिखर सम्मेलने सहभागितां कुरुतः। उत्तरप्रदेश विधानसभा निर्वाचनस्य तृतीय चरणाय अपि च पंजाबस्य एकस्मिन्नेव चरणे समायोजयिष्यमाणानां निर्वाचनानां प्रचाराय अद्य अन्तिमदिने प्रचाराभियानं चरमावस्थायाम् अस्ति। वित्तमन्त्री निर्मला सीतारमणः अद्य G20 इत्येतस्य 20 देशानां समूहस्य वित्तमन्त्रिणां केन्द्रीय बैंकानां अध्यक्षाणां च उपवेशने सहभागम् अकरोत्। गुजराते अहमदाबादस्थेन एकेन विशिष्ट न्यायालयेन 28,000 वर्षीये विस्फोट प्रकरणे सिद्धेभ्यः 38 दोषेभ्यः मृत्युदण्डः श्रावितः। अपि च विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अद्य जर्मनी फ्रांसयोः 6-दिवसीय यात्रार्थं प्रतिष्ठते। जर्मनी यात्रावधौ सह म्यूनिक सुरक्षा सम्मेलने सहभागं करिष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथावस्थं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अबुधाब्याः राजकुमारः, संयुक्तारबामीरात सशस्त्र बलस्य उपप्रमुखः कमाण्डर शेख मोहम्मद बिन जायेद अल नहयानः च अद्य एकस्मिन् प्रातिभासिके शिखर सम्मेलने सहभागितां कुरुतः। सम्मेलने व्यापकार्थिक सहभागितां दृढयितुं विचारणा भविष्यति। अस्मदीयः वार्ताहरः असूचयत् यत् उभौ नेतारौ पारस्परिक सहयोगं क्षेत्रीयान् अन्ताराष्ट्रियान् च हितविषयान् अभिलक्ष्य विमर्शं करिष्यतः। ध्यानास्पदमस्ति यत् भारतं स्वकीयायाः स्वतन्त्रतायाः 75वीं वर्षपूर्तिम् अभिलक्ष्य स्वातन्त्र्यस्य अमृत महोत्सवम् आमानयति। अपरतः संयुक्तारबामीरातः अपि स्वस्थापनायाः स्वर्ण जयन्त्युत्सवम् आयोजयति। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां स्वीयावासे सिख समुदायस्य गणमान्य जनैः साकं मेलितवान्। उपवेशनेऽस्मिन् दिल्ली गुरुद्वारा समितेः अध्यक्षः हरमीत सिंह कालका, पद्मश्री बाबा बलवीर सिंहजी सचिवालयः, करनालस्य डेरा बाबा जंग सिंहस्य बाबा जोगा सिंहः, शिरोमणि अकाली बुद्ध दलस्य बाबा जस्सा सिंह, कार सेवा आनंदपुर साहिबस्य जत्थेदार बाबा साहिब सिंह च सम्मिलिताः आसन्। उत्तर प्रदेश विधानसभा निर्वाचनस्य तृतीय चरणाय अपि च पंजाबस्य एकस्मिन्नेव चरणे समायोजयिष्यमाणानां निर्वाचनानां प्रचाराय अद्य अन्तिमे दिने प्रचाराभियानं चरमावस्थायाम् अस्ति। राजनैतिक दलैः उत्तर प्रदेशस्य अग्रिम चरणेभ्यः अपि च मणिपुरस्य द्वाभ्यां चरणाभ्यां निर्वाचनेभ्यः प्रचाराभियानं तीव्रीकृतम्। विभिन्न दलानां मुख्य प्रचारिकाः प्रमुख नेतारश्चापि जनसभाः कुर्वन्ति। उत्तर प्रदेशे तृतीय चरणस्य मतदानं 16 जनपदानां 59 विधानसभा क्षेत्रेषु अस्मिन् मासे 20 दिनांके भविष्यति। सममेव 17,100 सदस्यीय पंजाब विधानसभा निर्वाचनाय एकस्मिन् एव चरणे मतदानं भविष्यति। उत्तर प्रदेशस्य सप्तम चरणाय असमस्य माजुली आसनाय च विधानसभा उपनिर्वाचनं भविष्यति। ह्यः सायं यावत् त्रिप्रत्याशिभिः नामांकनपत्रं पञ्जीकृतम्। अद्य नामांकनपत्राणाम् अन्वीक्षणं प्रचलति। सोमवासरं यावत् नामांकनं प्रत्यर्पयितुं शक्ष्यते। पंजाब विधानसभा निर्वाचनाय स्पर्धांगणे 4,300+1,000 प्रत्याशिनः सन्ति। साहनेवाल पटियाला इत्येतयोः ग्रामीणासनेभ्यः सर्वाधिकाः 19 प्रत्याशिनः, तत्रैव दिननगर आसनाय न्यूनतम 5 प्रत्याशिनः स्पर्धांगणे सन्ति। मणिपुरे प्रथमे चरणे 6 जनपदानां
त्रिंशदासनेषु मतदानम् अस्मिन् मासे अष्टाविंशति दिनांके भविष्यति। अस्मिन् चरणे स्पर्धांगणे 15 महिलाः समेत्य 370 प्रत्याशिनः सन्ति। मणिपुरस्य द्वितीय चरणाय मतदानम् 10 द्वाविंशति आसनेषु अग्रिममासे 5 भविष्यति। उत्तरप्रदेशे 7 अन्तिमं च चरणाय विधानसभा निर्वाचनाय नामांकनस्य प्रक्रिया ह्यः समाप्ता। ह्यः सायंकालं यावत् आहत्य 48.8 नामांकनानि पंजीकृतानि। अस्मै चरणाय मतदानम् अग्रिममासस्य 7 9 चतुःपञ्चाशत् विधानसभाक्षेत्रेषु भविष्यति। कोरोना प्रकरणेषु अपचिति कारणेन निर्वाचनायोगेन 5 नैर्वाचनिक प्रचाराय शैथिल्यं प्रदत्तम्। संशोधित निर्देशानुसारेण एतेषु 5 प्रातः 6 रात्रौ 10 यावत् प्रचारकार्यं कर्तुं शक्यते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। वित्तमन्त्री निर्मला सीतारमणः अद्य G20 इत्येतस्य 20 देशानां समूहस्य वित्तमन्त्रिणां केन्द्रीय बैंकानां अध्यक्षाणां च उपवेशने सहभागम् अकरोत्। अत्र सतत वित्ताधारभूत स्वरूपमधिकृत्य विस्तरतः विचारणा जाता। अस्य देशसमूहस्य शासनाध्यक्षाणां सम्मेलनम् अस्मिन् वर्षे नवम्बर मासे इण्डोनेशियायाः बालीनगर्याम् आयोजयिष्यते। साम्प्रतं G20 इति 20 देशानाम् अध्यक्षताम् इण्डोनेशिया करोति। भारतेन राष्ट्रव्यापि कोविड्रोधी सूच्यौषध प्रदानाभियानान्तर्गतं साम्प्रतं यावत् 64,470,000 सूच्यौषधानि जनेभ्यः प्रदत्तानि। स्वास्थ्य मन्त्रालयेनोक्तं यत् ह्यः 86,37,00,000 एतानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। स्वस्थतामितिः समभिवर्ध्य 98.12% संजाता। गुजराते अहमदाबादस्थेन एकेन विशिष्ट न्यायालयेन 28,000 विस्फोट प्रकरणे सिद्धेभ्यः 38 दोषेभ्यः मृत्युदण्डः श्रावितः। अस्मिन् विस्फोटे 56 जनाः हताः, 200 च व्रणिताः जाताः। विशिष्टेन न्यायाधीशेन एआर पटेलेन एषः निर्णयः श्रावितः। न्यायालयेन प्रत्येकं पीडित परिवाराय 1,00,000 गंभीररूपेण आहतेभ्यः प्रत्येकं 50,000 सहायता राशिं प्रदातुम् आदिष्टमस्ति। विदेशमन्त्री डॉ सुब्रह्मण्यम् जयशंकरः अद्य जर्मनी फ्रांसयोः 6 यात्रार्थं प्रतिष्ठते। जर्मनी यात्रावधौ सः म्यूनिक सुरक्षा सम्मेलने सहभागं करिष्यति। डॉ जयशंकरः सम्मेलने वर्तमानां विदेशमन्त्रिभिः अन्यैः च शिष्टमण्डलैः समं द्विपाक्षिकम् उपवेशनम् आकारयिष्यति। यात्रायाः द्वितीये चरणे फरवरी मासस्य 20 दिनांके विदेशमन्त्री पेरिसे फ्रांसीय समकक्षेण समं उभयपाक्षिके सम्मेलने सहभागं करिष्यति। जापानदेशे अग्रिममासात् वैदेशिक छात्रेभ्यः व्यापारिभ्यः च सीमित संख्यायां प्रवेशानुमतिः भविष्यति। जापानस्य प्रधानमन्त्री फुमियो किशिदा ह्यः वार्ताहर सम्मेलने उक्तवान् यत् पर्यटकान् विहाय वैदेशिकेभ्यः प्रवेशानुमतिः भविष्यति। स्वास्थ्य मन्त्रालयेनोक्तं यत् केन्द्रेण अधुना यावत् राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च 670,00,170,000 कोरोनारोधी सूच्यौषधानि निःशुल्करूपेण प्रदत्तानि। एतेषु सूच्यौषधेषु 140,00,11,00,000 सूच्यौषधानि इदानीमपि राज्याणि सन्धारयन्ति। अपि च क्रीडावार्तासु, भारत वेस्ट इण्डीजयोर्मध्ये कोलकातायाः ईडन गार्डन्स क्रीडांगणे द्वितीया 20-20 क्षेपचक्रीया अन्ताराष्ट्रिय क्रिकेट स्पर्धा अद्य सायंकाले आयोज्यते। ह्यः रात्रौ कोलकातायां प्रथमे द्वन्द्वे भारतेन वेस्ट इण्डीज दलं 6 क्रीडकैः पराजितम्। इति वार्ताः।